श्रीमन्नारायणीयं दशकं 68। तव विलोकना कृष्ण गोपिका जनाः प्रमदसङ्कुला कृष्ण पङ्कजेक्षणा अमृतधारया कृष्ण संप्लुता इव स्तिमिततां दधुः कृष्ण त्वत्पुरोगताः तदनु काचन कृष्ण त्वत्कराम्बुजम् सपदि गृह्णति कृष्ण निर्विशङ्कितम् घनपयोधरे कृष्ण सन्निधाय सा पुलकसंवृता कृष्ण तस्थुषी चिरम् तव विभो परा कृष्ण कोमलम्बुजम् निजगलान्तरे कृष्ण पर्यवेष्टयत् गलसमुद्गतम् कृष्ण प्राणमारुतम् प्रतिनिरुन्धतीव कृष्ण अतिहर्षुला अपगतत्रपा कृष्ण कापि कामिनी तव मुखाम्बुजात् कृष्ण पूगचर्वितम् प्रतिगृह्यत कृष्ण वक्त्रपङ्कजे निदधति गता कृष्ण पूर्णकामता विकरुणो वने कृष्ण संविहाय माम् अपगतोऽसि का कृष्ण त्वामिह स्पृशेत् इति सरोषया कृष्ण तावदेकया सजललोचनम् कृष्ण वीक्षितो भवान् इति मुदाकुलैर्कृष्ण वल्लवीजनैः सममुपागतो कृष्ण यामुने तटे मृदुकुचाम्बरैः कृष्ण कल्पितासने घुसृणभासुरे कृष्ण पर्यशोपथाः कतिविधा कृपा कृष्ण केऽपि सर्वतो धृतदयोदयाः कृष्ण केचिदाश्रिते कतिचिदीदृशा कृष्ण मादृशेष्वपि इत्यभिहितो भवान् कृष्ण पल्लवीजनैः अयि कुमारिका राधे नैव शङ्क्यताम् कठिनतामयी राधे प्रेमकातरे मयि तु चेतसो राधे गोनुवृत्तये कृतमिदम् मयेति राधे ऊचिवान् भवान् अयि निशम्यताम् राधे जीववल्लभाः प्रियतमो जनो राधे नेदृशो मम तदिह रम्यताम् राधे रम्ययामिनी श्वनुपरोधमिति राधे आलपो विभो दिगिराधिकम् कृष्ण मोदमेदुरैः व्रजवधूजनैः कृष्ण साकमारमन् कलितकौतुको कृष्ण रासखेलने गुरुपुरीपते कृष्ण पाहि माम् गदात्।